எவ்ரிஒன், நம்ம சேனலை சப்ஸ்கிரைப் பண்ணி பெல் ஐகானை கிளிக் பண்ணுங்க. ஆல்ன்ற ஆப்ஷனை செட் பண்ணிக்கோங்க. அப்போ தான் நாங்கள் போடுற வீடியோஸ் நோட்டிஃபிகேஷனில் வரும். विबन्या गायत्नी विवद मबदानं बशुबदे इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने। तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद। मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने। तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद। मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहतसोलननिपृतम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहतसोलननिपृतम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहतसोलननिपृतम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहतसोलननिपृतम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहतसोलननिपृतम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहतसोलननिपृतम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहतसोलननिपृतम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहतसोलननिपृतम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने। तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद। मबदानं बसुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बसुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवां। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने। तदीय माधुर्यैरबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम् विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम् विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम् विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम् विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम् विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम् विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम् विबन्या गायत्नी विवद मबदानं बसुबदे इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यैरबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम् विबन्या गायत्नी विवद। मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्व्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्। विबन्या गायत्नी विवद मबदानं बशुबदे। इत्यारब्धे वक्तिं सलिदशिरसाधुवसने तदीय माधुर्यै रबलपिद तन्द्रीकलरवा। निजां वीणां वाणी निगलहदसोलननिपृदम्।